श्री स्वामी समर्थ. जय जय स्वामी समर्थ. कनकधारा स्तोत्र. नवरात्रीत तसेच दररोज हे स्तोत्र पठण श्रवण केल्यानं सद्भाग्य उदयाला येतं. अंगं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्ततिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयीनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ने श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालेकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम्. अंगं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः
प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्ततिह मन्थरमीक्षणार्धम् मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालाकृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्ततिह मन्थरमीक्षणार्धम् मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय
पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा महुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियमदिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किन्विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयीनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताय तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ने श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः
मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालेकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धम् मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध
मिन्दीवरोदरसहोधरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ने श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालाकृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धम् मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोधरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ने श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय
नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसिस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा महुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ने श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुतवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसिस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा महुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः
बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिनेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालेकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुधवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियमदिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरतीया तडिदङ्गनेव मातुः समस्तजगतां महिनेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धं मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान्
नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुतवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम् त्रैमयीं त्रिभुवनमातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम् अङ्गं हरे पुलकभूषणमाश्रयन्ति भृगाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणीहितानि गतागतानि मालाकृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलितारमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनायाः बाह्यन्तरे मधुजिताः श्रितकौस्तुभेया हारावलिच हरिनिलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महिमेयमक्षी भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मय्यापतेत्तदिहमन्तरमीक्षणार्धम् मन्दालसाक्षी मकराकरकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयात्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरिष्टां पुष्टिकृशिष्ट मम पुष्करविष्टरायाः तद्यात्ययानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किं विहङ्गशीशो निषन्ने दुष्कर्मधर्ममपनीय चिराय दुर्रान् नारायणप्रणयिनि नयनाम्बुवा धीरदेवतेति गरुडध्वजभामिनीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयसिद्धिषु संस्थिताये तस्यै नमः श्रीभुवनेकगुरोस्तुरन्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रत्ते नमोऽस्तु रमणीयगुणाश्रयाय शक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालीकविभावनाय नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय नमोऽस्तु हेमाम्बुजपीठिकाय नमोऽस्तु भूमण्डलनायिकाय नमोऽस्तु देवादिदयापराय नमोऽस्तु शारङ्गयुतवल्लभाय नमोऽस्तु देवे भृगुनन्दनाय नमोऽस्तु विष्णोरुरसीस्थिताय नमोऽस्तु लक्ष्मे कमलाललाय नमोऽस्तु दामोदरवल्लभाय नमोऽस्तु कान्ते कमलेक्षणाय नमोऽस्तु भूते भुवनप्रसूते नमोऽस्तु देवादिभिरर्चिताय नमोऽस्तु नन्दात्मजवल्लभाय स्तुवन्ति ये स्तुतिभिरमुभिरन्वहम्
त्रैमयीं त्रिभुवन्मातरं रमां पुनाधिका गुरुधनभाग्यभागिनो भवन्ति ते भवमनुभाविताशयाः इति श्रीमद्भगवत्पादशङ्कराचार्यकृतः कनकलक्ष्मीधारास्तवः सम्पूर्णम्।